ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधीसाक्षिभूतम् वाती त्रिगुणरहितं तत्सत्परमात्मने नमः ॐ शं नो मित्रः शं वरुणः शं नो भवद्विद्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् अवतु वक्तारम् ॐ शान्ति शान्तिशान्ति सह नौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ यश्चन्दसामृषभो विश्वरूप छन्दोभ्योऽध्यमृतात्सम्बभूव समेन्द्रो मेधया स्णोतु अमृत से देधारणों भूयासम शरीर मे विचर्षण जिह्वा मे मधुमत्मा कर्ण्या भूरि विश्रुव ब्रह्मण कोशोसी मेधया पिहितः श्रुत मे ओम शांति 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 कीर्तिः पृष्टम् गिरेरि वा ऊर्ध्वपवित्रो गिरे वाजिनीव स्वमृतमस्मि द्रविणं समर्चसन् सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम् ॐ शान्तिः शान्ति शान्तिः पूर्णमिदम् पुर्ना पूर्णात् पूर्णमुदच्यते पुर्ना पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति ॐ आप्यायन्दु ममाङ्गानि वाक्प्राणचक्षुश्रोत्रमधोबलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्मनिराकुर्यां मा ब्रह्मनिरागरूदनिरागरणमस्तु निराघरणं निरा मे अस्तु निरा तदात्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ओम् शान्ति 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 ॐ वाङ्मे मनसि प्रतिष्ठिता मनोमे वाचि प्रतिष्ठितम् आविरा बर्म एधि वेदस्य महाणीस्तः श्रुतम् मे मा प्रहासी अनेनाधीतेनाहोरात्रान् सन्दधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारतु वक्तार शान्ति शान्ति शान्तिः ॐ त्र्यम्बगं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुगमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुगमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् ॐ त्रयं भगमे जामहे सुगंधिम पुष्टे वर्धनम् उरुवारुगमी व बंधनात् मृत्योर्